नमस्सर्वेभ्यः। अस्माकं समासवर्गे भवतां सर्वेषां स्वागतम्। अस्माकं विषयः अस्ति अत्र गतिसमासः इति। तत्र गतिश्च इति सूत्रेण प्रादीनां क्रियायोगे गतिसंज्ञा भवति। तादृशगतिसंज्ञकस्य कृदन्तप्रातिपदिकेन यः समासः सः समासः गतिसमासः। तर्हि न केवलं प्रादीनां गतिसंज्ञा भवति परन्तु अन्यशब्दानामपि गतिसंज्ञा भवति अन्यैः सूत्रैः। तर्हि तत्र 19 सूत्राणि सन्ति यैः गतिसंज्ञा जायते। तत्र आदौ अस्ति ऊर्यादिच्छ्वीदाचश्च इति सूत्रं। तेन सूत्रेण ऊर्यादिगणे ये शब्दाः सन्ति स्वीप्रत्ययान्तशब्दः दाच् प्रत्ययान्तशब्दः इतेषां क्रियायोगे कृब्बस्तियोगे गतिसंज्ञा भवति। तर्हि ऊर्यादिगणे उररि ऊरि ऊरीकृत्य उररीकृत्य अङ्गीकारं कृत्वा इत्येवं रीत्या तत्र समस्तपदानि भवन्ति। अनन्तरं स्वीप्रत्ययान्तशब्दः अशुक्लं शुक्लं कृत्वा शुक्लीकृत्य स्वीप्रत्ययस्य विधानं तत्र तु तद्भावे कृब्बस्तियोगे सम्पद्यकर्तरि श्वी इति सूत्रेण स्वीप्रत्ययः विधीयते। अनन्तरं दाच् प्रत्ययान्तशब्दः यत्र अव्यक्त अनुकरणात् यस्मिन् अव्यक्त अनुकरणवाची शब्दः यस्मिन् अच्वर्णद्वयं वर्तते अपि च इति शब्दः परः न वर्तते तादृशशब्दात् दाच् प्रत्ययस्य विधानं भवति। यथा अत्र पटपटाकृत्य इत्येवं रीत्या तत्र रूपाणि एवं रीत्या भवन्ति। तत्र अव्यक्त अनुकरणात् द्वयच् अवरार्धात् अनितौ डाच् इति सूत्रेण डाच् प्रत्ययस्य विधानं भवति। तर्हि तत्र शब्दः पठत् इति अदन्तशब्दः अन्तः शब्दः। तर्हि अदन्तः इत्युक्ते तत्र न केवलं ह्रस्वकारः परन्तु तकारः अपि अस्ति। अन्तः शब्दः यत्र वर्तते यस्मिन् अच्वर्णद्वयं वर्तते तस्य द्वित्वं भवति। तादृशशब्दस्य द्वित्वं भवति तस्मात् दाच् प्रत्ययस्य विधानमपि भवति। तदनन्तरम् अस्माभिः दृष्टम् अनुकरणं च अनितिपरम् इति सूत्रं। तत्र कश्चन अनुकरणवाची शब्दः कश्चन शब्दः वर्तते यस्य अनुकरणं क्रियते तादृशशब्दस्य यदा क्रियायोगः भवति तदानीं तादृशशब्दस्य अनुकरणवाची शब्दस्य गतिसंज्ञा भवति। परन्तु इति शब्दः परः न भवेत्। इति शब्दः परः वर्तते चेत् तत्र गतिसंज्ञा न जायते। यथा काट्कृत्य श्रत्कृत्य इत्यादीनि समस्तपदानि भवन्ति। अनन्तरम् आदर अनादरयोः सदसति इति अनन्तरम् अग्रिमं सूत्रम्। आदर अनादरयोः सदसति इति तर्हि सत् शब्दः आदरार्थे भवति असत् शब्दः अनादरार्थे भवति। एतयोः क्रियायोगे गतिसंज्ञा भवति। तर्हि सत्कृत्य इत्युक्ते आदरं कृत्वा इत्यर्थः। सत्कृत्य असत्कृत्य इति समस्तपदानि तत्र समस्तपदानि एवं रीत्या भवितुमर्हति। सत्कृतः असत्कृतः इति रीत्या भवितुम् अर्हन्ति। अनन्तरं भूषणे अलम् इत्यनेन सूत्रेण भूषणार्थे अलं शब्दस्य क्रियायोगे गतिसंज्ञा भवति। तर्हि अलं शब्दस्य चत्वारः अर्थाः सन्ति। तेषु अर्थेषु भूषणार्थे एव क्रियायोगे गतिसंज्ञा भवति। तर्हि अलङ्कृत्य इत्युक्ते अलङ्कारं कृत्वा इत्यर्थे अलङ्कृत्य इति समस्तपदम्। तदनन्तरम् अत्र सर्वत्र केवलं ल्यबन्तरूपमेव दृश्यते परन्तु अन्य कोऽपि कृत्प्रत्ययः भवितुमर्हति। अन्तर् अपरिग्रहे परिग्रह इत्युक्ते स्वीकरणम् अपरिग्रह इत्युक्ते अस्वीकरणम्। अत्र अन्तर् इति शब्दस्य स्वीकरणम् इति अर्थः नास्ति परन्तु मध्ये इति अर्थः यदा भवति तदानीं क्रियायोगे गतिसंज्ञा भवति। यथा मध्ये हत्वा इत्युक्ते अन्तर्हत्य गृहं गतः इत्यत्र अन्तर्हत्य इति समस्तपदमस्ति। यदि अत्र विवक्षा एवम् अस्ति अन्तर्शब्दस्य स्वीकरणम् इत्यर्थः अस्ति। यथा अत्र श्येनः मूषिकाम् अन्तर्हत्वा गतः तत्र अन्तर् इति शब्दस्य स्वीकरणम् इत्यर्थः इत्युक्ते मूषिकस्य ग्रहणम् इत्यर्थः।
अतः तत्र समासः न भवति, गतिसंज्ञा अपि न भवति। अतः अन्तर्हत्वा इति त्वा प्रत्यान्तशब्दः, न तु ल्यबन्तः। समासः अस्ति चेदेव ल्यबादेशः भवति। समासे नैपूर्वे त्वो ल्यप् इत्यनेन ल्यबादेशः समासप्रसङ्गे एव भवति। समासः नास्ति चेत् ल्यबादेशः न भवति। तत्पश्चात् कणे मनसि श्रद्धा प्रतिगाते इति सूत्रेण कणे इति किञ्चित् अव्ययं, मनः इति कश्चन शब्दः, अनयोः श्रद्धाप्रतिघातार्थे इत्युक्ते सम्पूर्णरीत्या इच्छायाः तृप्तिः इत्यस्मिन् अर्थे क्रियायोगे गतिसंज्ञा भवति। कणे हत्य पयः पिबति इत्युक्ते सम्पूर्णतया तृप्तिपर्यन्तं पिबति इत्यर्थः। मनोहत्य पयः पिबति इत्यत्रापि समानः अर्थः, तृप्तिपर्यन्तं पयः पिबति इति अर्थः। अनन्तरं पुरोऽव्ययम् इति, अत्र पुरः इति कश्चन शब्दः तद्धितप्रत्ययान्तशब्दः पुरः इति शब्दः। वस्तुतः पूर्वः इत्यस्य स्थाने एव पुरः इति आदेशः भवति। पूर्वः इति शब्दस्य चत्वारः अर्थाः सन्ति। दिशा, देशः, कालः, दिक्, देशः, कालः इति एते अर्थाः सन्ति। पुरः इति शब्दस्य अपि सः एव अर्थः। अत्र पुरस्कृत्य इति अत्र समस्तपदम् अस्ति पुरोऽव्ययम् इत्यनेन। पुरः इति अव्ययस्य स्वप्रत्ययेन समासः, स्वास्थाने ल्यबादेशः समासे पुरस्कृत्य इति समस्तपदम्। अनन्तरम् अस्तं च, अग्रिमसूत्रमस्ति अस्तं च। तर्हि अस्तम् इति अव्ययं क्रियायोगे गतिसंज्ञकं भवति। तर्हि अस्तं गत्वा, अस्तं गतः, अस्तं गत्य, अस्तं गतः इति एवं रीत्या समस्तपदानि भवितुम् अर्हन्ति। तदनन्तरम् अस्तम् इति शब्दः अव्ययं नास्ति चेत् तदानीं तत्र गतिसमासः न भवति। अस्तम् इति शब्दः अव्ययं भवेत्। अनन्तरम् अच्छगत्यर्थवदेषु इति सूत्रमस्ति। तर्हि अच्छ शब्दः अभिमुखार्थे वर्तते। अच्छ इति अव्ययम् अस्ति। तस्य गत्यर्थकधातोः योगे, वद् धातोः योगे गतिसंज्ञा भवति। अच्छगत्वा, अच्छगत्य, अच्छगत्य। तर्हि ज्ञानप्रापणार्थं गुरुम् अच्छगत्य सः प्रणमति इति वयं वक्तुं शक्नुमः। इत्येवं रीत्या तत्र सम्मुखीकरणम् एव अच्छगत्य। अच्छोद्य इति वद् धातोः योगे अच्छोद्य इत्युक्ते अभिमुखीकृत्वा वदति इत्यर्थः। अच्छोद्य इत्युक्ते समीपं गत्वा वदति इत्यर्थः। यदि अच्छ इति अव्ययस्य अन्ये अपि अर्थाः सन्ति। निर्मलः, इन्द्रियं, वल्लुकः इति तादृश अर्थेषु तु गतिसंज्ञा न भवति। केवलम् अभिमुखीकरणम् इत्यस्मिन् अर्थे एव गतिसंज्ञा भवति। तदानीमेव समासः। तदनन्तरम् अधोनुपदेशे इति सूत्रं। तर्हि अधस् इति कश्चन शब्दः, अधस् इति शब्दस्य उपदेशस्य विषयः नास्ति चेत् अधस् शब्दस्य क्रियायोगे गतिसंज्ञा भवति। उपदेशस्य विषयः नास्ति इत्युक्ते तत्र कश्चन पुरुषः अन्यः पुरुषः वदति चेत् उपदेशरूपेण तद् उपदेशः भवति। वयं स्वयमेव चिन्तयामः चेत् तद् उपदेशः नास्ति। तर्हि स्वयमेव अधः शब्देन स्वयमेव चिन्तयामः, तदानीं तत्र क्रियायोगे गतिसंज्ञा भवति। अधः कृत्य, अधः कृत्य इत्युक्ते अधः कृत्य इत्युक्ते तत्र तिरस्कृत्य इत्येव अर्थः अस्ति। अधः कृत्य, अधः कृत्य इति। अनन्तरं तिरोऽन्तर्धौ इति सूत्रं। तर्हि तिरोऽन्तर्धौ इति सूत्रे तिरस् इति शब्दः, तिरः इति अव्ययम्, अन्तर्धौ नाम व्यवधानम् इत्यस्मिन् अर्थे क्रियायोगे तिरस् शब्दस्य गतिसंज्ञा भवति। तर्हि अन्तर्धानं तिरोभूय इति वयं वदामः चेत् तिरोभूय इति समस्तपदं। तर्हि भूधातोः योगे तिरोभूय इति भवितुमर्हति। तर्हि अनेन सूत्रेण एव तिरस्कृत्य इति अपि भवितुमर्हति। परन्तु तत्र अग्रिमसूत्रमस्ति विभाषाक्री इति सूत्रं। तर्हि तिरस् इति एव शब्दः, अन्तर्धिः इति एव अर्थः अस्ति। तादृशशब्दस्य
कृ धातोः योगे गतिसंज्ञा भवति विकल्पेन। पूर्वस्मिन् सूत्रे क्रियायोगे गतिसंज्ञा भवति इति उक्तं, परन्तु अत्र कृ धातुः अस्ति चेत् विकल्पेन भवति। अतः एकस्मिन् पक्षे गतिसंज्ञा, अन्यस्मिन् पक्षे गतिसंज्ञा नास्ति। यस्मिन् पक्षे गतिसंज्ञा अस्ति तत्र तिरस्कृत्य इति रूपं, गतिसंज्ञा नास्ति चेत् तत्र सामान्यरूपं तिरः कृत्वा इति अपि भवितुमर्हति। गतिसंज्ञा अस्ति चेत् तत्र यतोहि कृत्य इत्यत्र कृ इति अस्ति, तत्र विशिष्टसूत्रम् अस्ति, अतः त्रीणि रूपाणि सम्भवन्ति। तिरसोऽन्यतरस्याम् इत्यनेन तिरस्कृत्य इत्यत्र कुपोः कपौ च इति सूत्रेण तिरस् इति सकारस्य सविशेषरूपम् इत्यनेन ऋत्वं, तदनन्तरं तत्र कुपोः कपौ च इत्यनेन एकस्मिन् पक्षे जिह्वामूलीयः, अन्यस्मिन् पक्षे विसर्गः, अतः तिरः कृत्य इति एकं रूपं, तिरस्कृत्य इति एकं रूपम्। अनन्तरं तिरसोऽन्यतरस्याम् इति सूत्रेण सकारादेशः भवति विसर्गस्य स्थाने, अतः तिरस्कृत्य इति आहत्य त्रीणि रूपाणि समासे। व्यस्तप्रयोगे तिरः कृत्वा इत्यपि व्यस्तप्रयोगे भवितुमर्हति। तिरः कृत्वा इति वयं वदामः चेत् तत्र इतोपि पुनः कुपोः कपौ च इति आगच्छति। तिरः कृत्वा तिरः कृत्वा इति आहत्य तत्र पञ्च रूपाणि भवितुमर्हन्ति। त्रीणि समस्तपदानि, अनन्तरं रूपद्वयं व्यस्तप्रयोगः। अस्तु, तर्हि इदानीं वयं किं कुर्मः इति चेत् अत्र उदाहरणत् तिरस्कृत्य तिरः कृत्य ततः आरभ्य एकवारं पश्यामः। तदा वस्तुतः गतवर्गे दृष्टमासीत्, सत्यं गतवर्गे दृष्टमासीत्। ओके, हा तद् सर्वं दृष्टमासीत्। इदानीम् अग्रिमसूत्रमपि अस्माभिः दृष्टमासीत्, उपाजे अन्वाजे, उपाजेन्वाजे इति सूत्रं। तर्हि उपाजे इति किञ्चित् अव्ययम्, अन्वाजे इति किञ्चित् अव्ययं। यद्यपि तत्र सप्तमी विभक्तिः दृश्यते तथापि अव्ययमस्ति, अव्यये एव सप्तमी विभक्तिः दृश्यते। इत्युक्ते तत्र दुर्बलस्य साहाय्यम् इति एव तत्र उपाजे अन्वाजे अनयोः शब्दयोः अर्थः अस्ति। तयोः क्रियायोगे गतिसंज्ञा भवति। अत्र क्रियायोगे इत्युक्ते क्रिय इति धातोः योगे विकल्पेन गतिसंज्ञा भवति। विकल्पेन गतिसंज्ञा भवति, केवलं गतिसंज्ञायाः विषये विकल्पः अस्ति। तत्र निपातसंज्ञा अपि सर्वत्र भवति, निपातसंज्ञायाः विषये विकल्पः नास्ति। इत्युक्ते अव्ययमेव भवति। निपातसंज्ञा वर्तते इति कृत्वा उपाजे इति शब्दः अव्ययम् अस्ति, अन्वाजे इति शब्दः अपि अव्ययम् अस्ति। यदि निपातसंज्ञा अपि विकल्पेन भवति इति वयं वदामः, तदानीम् अव्ययमपि विकल्पेन भवेत्, परन्तु तथा नास्ति। अत्र केवलं गतिसंज्ञा विकल्पेन भवति, निपातसंज्ञा तु नित्यरूपेणैव भवति। उपाजे अन्वाजे इत्यनयोः शब्दयोः क्रिय इति धातोः योगे विकल्पेन गतिसंज्ञा भवति। यदा अनयोः शब्दयोः अर्थः भवति इत्युक्ते अनयोः दुर्बलस्य साहाय्यम् इत्यस्मिन् अर्थे अनयोः प्रयोगः। वस्तुतः सूत्रे तु अर्थः न दत्तः, परन्तु उपाजे अन्वाजे अनयोः शब्दयोः अर्थः अस्ति दुर्बलस्य बलप्रदानम् इति अर्थः अस्ति। एतदपि अस्माभिः गतवर्गे दृष्टमासीत्, उपाजे अन्वाजे इति। तर्हि उपाजे कृत्य एवमेव अन्वाजे कृत्य इति, उपाजे कृत्य उपाजे कृत्वा इति द्वयमपि भवति। यतोहि गतिसंज्ञा विकल्पेन भवति, व्यस्तप्रयोगः अपि शक्यते। एवमेव अन्वाजे कृत्य अन्वाजे कृत्वा इत्युक्ते दुर्बलस्य साहाय्यं कृत्वा इति अर्थः। इदानीम् अग्रिमसूत्रमस्ति साक्षात् प्रवृत्तीनि च इति। तत् सूत्रं इदानीं वयं पठामः। किं न अत्र अन्यत् अपि एकम् आसीत्। सरला भगिनी, भवती गतवर्गे वाक्यानि कृतवती खलु, तानि श्रावयितुम् इच्छति वा? अस्तु भगिनि,
पुरोस्कृत्य इति पुरो अन्यय किञ्चित् उच्चैः वदतु, न श्रूयते। अस्तु भगिनि। समीपे आगच्छतु। अस्तु, पुरो अव्ययम् इति यत् सूत्रमस्ति, शिष्य गुरुं पुरस्कृत्य पुरस्कारं स्वीकृतवान्। साधु, पुनः वदतु। शिष्य गुरुं पुरस्कृत्य पुरस्कारं स्वीकृतवान्। ओके ओके। अस्तु, अन्यमस्ति अस्तं गत्य मम कुलः न मत् कुलः अस्तं गत्य इति गुरु पुरस्कृत्य गुरु पुरस्कृत्य गुरुं पुरस्कृत्य गुरुं पुरस्कृत्य। अन्य अस्ति अस्तं गत्य दशरथ मतः कुल अस्तं गत्य इति चिन्तयित्वा विषादग्रस्त अभवत्। समीचीनम्। अन्यमस्ति अच्छ गत्यर्थे वदेषु बालकः मातापितरौ अच्छगम्य पादस्पर्शनं करोति। अच्छगत्य अपि भवेत्। अच्छगत्य पादस्पर्शनं करोति। ओके ओके, समीचीनम्। अच्छगम्य मातापितरौ इति उक्तवती वा? किम् उक्तवती? मातापितरौ। मातापितरौ इति न, मातापितरौ भवति। मातृपितरौ। मातृपितरौ। अस्तु, समीचीनं करोमि। अपि अन्यं प्रधानमन्त्री मोदी ग्रामीणः अच्छेद्य तेषां मताः प्राप्तवान्। किं किं पुनः वदतु। प्रधानमन्त्री मोदी ग्रामीणः अच्छेद्य तेषां मताः प्राप्तवान्। अच्छोद्य इत्युक्ते अत्र पश्यतु, एकशेषः इति यदा भवति तदानीं मातापितरौ इति अस्ति। मातापितरौ समासः। मातापितरौ इति भवेत् साधु इति अहं मातृपितरौ इति द्वन्द्वसमासः अस्ति। मातृपितरौ, माता च पिता च मातृपितरौ इति द्वन्द्वसमासः अस्ति। परन्तु एकशेषः इत्युक्ते सामान्यतया मातृपितरौ इति भवेत्, परन्तु तत्र अनङ् इति कश्चन आनङ् इति कश्चन आदेशः भवति तत्र, अतः मातापितरौ इत्येव वदामः। मातापितरौ। अस्तु। एकशेषः यदा भवति तदानीं पितरौ इति वदामः। तत्र माता च पिता च पितरौ। तो केवलं पितरौ अपि साधु अस्ति। पितरौ इति वदति चेत् साधु। आमाम्। सूत्रमस्ति पिता मात्रा सूत्रमस्ति न, पितरौ अपि च मातापितरौ। त्रिविधः वक्तुं शक्नुमः। मातापितरौ वा पितरौ इति। पुनः वदतु। मातृपितरौ अत्र इतरेतरद्वन्द्वः भवति। द्वितीयं भवति मातापितरौ यथा भवति आङ् इति उक्तवती। मातृपितरौ इति न भवति, तत्रैव अनङ् आदेशः भवति, अतः मातापितरौ इति जायते। अस्तु, मातापितरौ इति साधु अस्ति। आनङ् ऋतो द्वन्द्वे। किम्? आनङ् ऋतो द्वन्द्वे। आनङ् ऋतौ द्वन्द्वे। ओके, समीचीनम्। श्रूयते वा भगिनी मम ध्वनिः? वदतु, किं वदति भवती? पिता मात्रा अपि सूत्रमस्ति न, तत्र एकशेषः पितरौ अपि भवति, माता पितरौ वा इति उक्तं। पिता मात्रा इति सूत्रमस्ति न। पिता मात्रा इत्यनेन मातापितरौ पितरौ इति अस्ति। अस्तु, अनङ् आदेशार्थं सूत्रस्य संख्या का?
षष्ठमाध्यायस्य तृतीयपादस्य 25तमं सूत्रम् आनङ् द्वन्द्वे इति खलु ओके ओके समीचीनं मातापितरौ ओके समीचीनं तर्हि इदानीं अस्तु भगिनि अन्यत् किमपि वक्तव्यं वा इति वयं न साधु अस्ति इति एकं सम्यक् भगिनि यदि अधकृत्य इति अस्ति ते स्वीकृतवान् अनत्कृत्य वक्तुं शक्नुमः वा न किं किम् अधस्कृत्य इति अस्ति न अधकृत्य अधस्कृत्य तत्र अनत्कृत्य वयं वक्तुं शक्नुमः अनत्कृत्य इति वाक्ये नये समासः एव कर्तुमिच्छति वा आम् कर्तुं शक्यते अत्कृत्य इति रिगार्ड् डिस्रिगार्डिङ्ग् अनत्कृत्य इति आपोसिट् भवति न इति न अनद् किं वदति अधः शब्दः अस्ति अनदकृत्य अधकृत्य इस्य अर्थमस्ति डिस्रिगार्डिङ्ग् अनत्कृत्य इति भवति रिगार्डिङ्ग् रैट् अनदः इति वा अधः इत्युक्ते सः इति अर्थः सः अधः इति सः अधः शब्दः अनदः कृत्य इति वक्तुमिच्छति भवितुमर्हति भवितुमर्हति तो इति अहं लिखति गुरुशिष्यान् महावाक्यानि अनदकृत्य टिप्पणी लिखतु इति आदिशितवान् ओके ओके समीचीनं भगिनि अस्तु तिरोभूय इत्यस्ति कृष्ण गोपीभिः तिरोभूय रासलीला कृतवान् समीचीनं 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 सम्यक् एतत् पर्यन्तं लिखितवती सम्यक् भगिनि सम्यक् समीचीनं धन्यवादः अन्यैः प्रयासः कृतः वा कोऽपि वक्तुम् इच्छति मया एकं वाक्यमेव कृतवती भगिनी अन्तर्परिग्रहे अत्र बालकाः पुस्तकानि अन्तर्कृत्य वृत्तं गच्छन्ति सम्यक् वा तत्र अन्तर्शब्दस्य अन्तर्परिग्रहे इत्यत्र कृ धातोः प्रयोगः न दृश्यते भगिनि अन्तर्कृत्य इति तत्र हन् धातोः प्रयोगः एव अस्ति अन्तर्हत्य अन्तर्हत्य कृ धातोः उदाहरणं मया न दृष्टं किं साहित्ये कुत्रचित् अस्ति वा इति न जाने परन्तु व्याख्यानेषु कृ धातोः उदाहरणं नास्ति धन्यवादः भगिनी मम एकः प्रश्नः अस्ति अपाजे अन्वाजे इति सूत्रे उपाजे अन्वाजे इति सूत्रे यत् प्रथम वाक्यमस्ति उपाजे अन्वाजे च इति अव्ययशब्दो विभक्ति प्रतिरूपकौ निपातौ दुर्बलस्य विभक्ति प्रतिरूपकौ अहं न गतवती किम् अस्ति यतोहि उपाजे इति सप्तमी विभक्तिः दृश्यते खलु अव्ययम् अस्ति चेत् विभक्तिः न दृश्येत परन्तु दृश्यते अत्र विभक्तिः दृश्यते अतः विभक्तिः अस्ति तथापि तत्र अव्ययमेव अस्ति उपाजे इति दृष्ट्वा अव्ययं नास्ति इति मा चिन्तयतु यतोहि तत्र विभक्तिः दृश्यते यतोहि अव्ययात् आप्सुपः इत्यनेन विभक्तेः लुक् स्यात् खलु सामान्यतया परन्तु अत्र अपवादः अस्ति विभक्तिः अस्ति चेदपि अव्ययमेव अस्तु धन्यवादः ओके अस्तु तर्हि इदानीम् अग्रे गच्छामः वा विजयलक्ष्मी भगिनी अग्रे गच्छति वा साक्षात् प्रभृतीनि च आं भगिनि साक्षात् प्रभृतीनि च साक्षात् प्रभृतीनि शब्दरूपाणि क्रिञि विभाषा गतिसंज्ञानि भवन्ति संज्ञानि इति किमर्थं शब्दरूपाणि एवम् अस्तु
साक्षात् प्रभृतिः इति गणे पठिताः शब्दाः कृ धातोः योगे गतिसम्यकाः निपातसम्यकाः च भवन्ति। साक्षात् प्रभृतिः येषां तानि साक्षात् प्रभृतीनि बहुव्रीहिः। साक्षात् प्रभृतीनि प्रथमान्तं च अव्ययं द्विपदम् इदं सूत्रम् अस्तु। विभाषा क्रीञि इत्यस्मात् सूत्रात् विभाषा क्रीञि इत्यनयोः अनुवृत्तिः। उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः। गतिश्च इत्यस्मात् सूत्रात् गतिः इत्यस्य अनुवृत्तिः। प्राग्रीश्वरान् निपाताः इत्यस्य अधिकारः वर्तते इत्यतः गतिसंज्ञा निपातसंज्ञा च इत्यनयोः समुच्चयः भवति। अनुवृत्तिसहितसूत्रं साक्षात् प्रभृतीनि च क्रिञि क्रियायोगे विभाषा गतिः निपाताः। सूत्रमस्ति साक्षात् प्रभृतीनि च। संज्ञासूत्रं वा भगिनी? आम् आमां संज्ञा एव प्रतिसंज्ञा। अस्तु। साक्षात् प्रभृतिः येषां तानि इति बहुव्रीहिसमासः कृत्वा साक्षात् प्रभृतीनि इति लभ्यते। च इति अव्ययपदं द्विपदम् इदं सूत्रम्। अत्र क्रिञि इति कृ धातोः डुक्री इति अस्ति खलु। डुक्री कृ धातोः योगे इति अर्थः। साक्षात् प्रभृतिः इति गणे पठिताः शब्दाः अस्तु। प्रथमः शब्दः एतत् साक्षात् इति। तस्मिन् गणे पठिताः शब्दाः कृ धातोः योगे गतिसंज्ञकाः भवन्ति निपातसंज्ञकाः च भवन्ति। अत्र विभाषा कृञि इति सूत्रात् विभाषा इत्यस्य अनुवृत्तिः क्रिञि सम्पूर्णसूत्रस्य अनुवृत्तिः। उपसर्गाः क्रियायोगे इत्यस्मात् सूत्रात् क्रियायोगे इत्यस्य अनुवृत्तिः। गतिश्च इति सूत्रात् गतिः इत्यस्य अनुवृत्तिः। प्राग्रीश्वरान् निपाताः इत्यस्य अधिकारः। अतः अत्र गतिसंज्ञा निपातसंज्ञा द्वयोः समुच्चयः भवति। अनुवृत्तिसहितसूत्रम् अस्ति साक्षात् प्रभृतीनि च क्रिञि क्रियायोगे विभाषा गतिः निपाताः। साक्षात् इति गणे बहवः शब्दाः पठिताः। प्रथमः शब्दः अस्ति साक्षात् इति। तत्र विभाषा क्रिञि इत्यस्य अनुवृत्ति अस्ति। अतः कृ धातोः योगे अस्मिन् गणे ये शब्दाः ये शब्दाः पठिताः तेषां कृ धातोः योगे विकल्पेन गतिसंज्ञा भवति। अपि च प्राग्वीश्वरान् निपाताः इत्यस्य अधिकारे पठिताः सन्ति इति कृत्वा निपातसंज्ञा अपि भवति इति सूत्रस्य अर्थः। सम्यक् वा भगिनि? सम्यक् धन्यवादः। सम्यक् अस्ति। तर्हि साक्षात् प्रभृतिः इति कश्चन गणः अस्ति। तत्र बहवः शब्दाः सन्ति। तेषां क्रिये धातोः कृ धातोः योगे विकल्पेन प्रतिसंज्ञा निपातसंज्ञा च भवति। अस्तु। तर्हि इदानीम् अरुणा भगिनी पठति वा अग्रे के शब्दाः इति? भगिनी अत्र च इति अस्ति तत् च करणं किमर्थमस्ति? यतोहि सर्वेषां शब्दानां तु अत्र अनुवृत्तिरूपेण स्वीकृताः सन्ति सर्वे शब्दाः। तर्हि च करणं चकारकरणं तु क्रिय विभाषा
तस्य अपि इत्युक्ते अनुवृत्तिः अस्ति खलु विभाषा च इत्यनेन एव अनुवृत्तिः अस्ति इति ज्ञायते अत्र यतोहि पूर्वस्मिन् सूत्रे विभाषाक्रिया इत्यस्य अनुवृत्तिः स्वीकृता आसीत् ओके इत्युक्ते आदौ अस्माकं सूत्रमस्ति विभाषाक्रिये इति सूत्रं तस्य साक्षात् अनन्तरं सूत्रमस्ति उपाजेयन्वाजे तत्रापि विभाषाक्रिय इत्यनयोः अनुवृत्तिः अस्ति तर्हि तदनन्तरं चकारग्रहणेन अत्र एव अनुवृत्तिः समाप्यते इति वक्तुमिच्छति ततः अग्रे अग्रिमसूत्रं यदा वयं पश्यामः अनत्यधाने इत्यत्र वस्तुतः तत्रापि विभाषाक्रिय इत्यस्य अनुवृत्तिः अस्ति साक्षात् प्रवृत्तीनि च चकारग्रहणं किमर्थम् इति प्रश्नः वा पश्यामि भगिनि भवती अधुना भगिनी अनन्तरं पठतु साक्षात् प्रवृत्तिगणे एतशब्दाः पठिताः सन्ति साक्षात् मिथ्या चिन्ता भद्रा रोचना आस्था अमा अद्धा प्राजरीया प्राजरुहा बीजर्या संसार्या अर्थे लवणम् उष्णं शीतम् उदकम् आर्द्रम् अग्नौ वशे विकर्षणे विहसने प्रतपने पादुष् नमस् इति सूत्रे व्यक्तं साक्षात् प्रवृत्तिनि च इति यत्र साक्षात् प्रवृत्ति इति एकगण अस्ति अत्र ये शब्दाः अस्ति इति दत्तं साक्षात् विद्या इति 24तमं धातवः अस्ति पदाः सन्ति धातु समीचीनं समीचीनम् इत्युक्ते उपाजे अन्वाजे इत्यत्रापि विभाषा क्रियगतिसंज्ञा भवति इत्यस्ति तदनन्तरं साक्षात् प्रवृत्तिनि इत्यत्रापि विभाषा क्रिया इति धातोः योगः वर्तते तदनन्तरम् अनत्यधान उरसि मनसि इत्यत्रापि कृधातोः योगे विकल्पेन गतिसंज्ञा इति अस्ति तर्हि किमर्थं मध्ये चकारग्रहणम् इति प्रश्नः समीचीनः अस्ति किञ्चित् चिन्तयामः भगिनि अस्तु भगिनि अस्तु प्रथमम् उदाहरणं स्वीकरोतु अरुणा भगिनी अनन्तरमपि च इति अस्ति भगिनि कुत्र मध्ये पदे निवचने च तत्रापि क्री इत्यस्य ग्रहणम् अस्ति तत्रापि च इति अस्ति मध्ये पदे निवचने च तत्र तु चकारात् अनत्यादान इत्यस्य अनुवृत्तिः अस्ति अनत्याधाने अत्र तु चकारग्रहणेन इत्युक्ते पूर्वस्मात् अर्थः तत्र कश्चन अर्थः आयाति वा इति तत्र तादृश अर्थः न दृश्यते अत्र तर्हि प्रवृत्तीनि च इति पश्यामः किमर्थं चकारग्रहणं वर्तते इति अस्तु प्रथमम् उदाहरणं करोतु भगिनि अरुणा भगिनी साक्षात् प्रवृत्तिनि च सूत्रे वयं पठितवन्तः साक्षात् इति गणे बहवः शब्दाः सन्ति प्रथमं साक्षात् अर्थमस्ति डैरेक्ट्लि इन् पर्सन् समासः साक्षात्कृत्य having realized directly उदाहरणमस्ति सः ध्यानेन ईश्वरं साक्षात्कृत्य परमशान्तिं प्राप्तवान् तदेव भगिनि समीचीनं
सम्यक् सम्यक् अस्तु भगिनि धन्यवादः भगिनि तत्र न्यासे दत्तमस्ति यत् च्वीग्रहणस्य कृते मण्डूकप्लुत्या अनयोः अनुवृत्तिः अस्ति इति कारणात् सूत्रद्वयस्य ऊर्यादिच्वीडातश्च अपि च अच्छगत्यर्थवदेषु इत्यस्मात् च्वीग्रहणमण्डूकप्लुत्या अनुवृत्ति आगच्छति इति कृत्वा च ग्रहणं भवति इति प्रायः विवक्षितं पश्यतु भगिनि एकवारम् तत्र चकारस्य विषये नास्ति भगिनि कुत्र अस्ति चकारस्य विषये ऊर्यादिच्वीदाचश्च इत्यत्र स्वीग्रहणम् अच्छगत्यर्थवदेषु इत्यतः च अर्थग्रहणम् इह मण्डुकप्लुतिन्यायेन अनुवर्तते इत्यस्य च अर्थग्रहणम् इह इति उक्तं तत्र इत्यतः च अर्थग्रहणम् इत्यतः अर्थग्रहणम् इति च्वी अर्थग्रहणम् इति अस्ति च्वी अर्थ च्वीति भवति इत्यतः च अर्थग्रहणम् इह किल न च इत्युक्ते ओरिजिनल् पश्यामः भगिनि अत्र सम्टैम्स् मुद्रणदोषः भवितुमर्हति तत्र पुस्तके वयं दृष्ट्वा वयम् अवगच्छामः तत्र चकारग्रहणस्य विषये वदन् अस्ति वा अन्यत् अथवा सम्पूर्णतया सूत्रस्य उदाहरणानि दृष्ट्वा वयं चिन्तयामः भवती एतत् पश्यतु हा समीचीनम् अरुणा भगिनी इदानीम् अग्रे उषा भगिनी पठितुम् इच्छति वा मिथ्या इति शब्दस्य आं भगिनि मिथ्या इति मिथ्या meaning falsely or untruly mithya kritya having falsified or lied vakyam asti sah satyavachanam mithya kritya sabhayam vivadam kritavan मिथ्या इति शब्दः साक्षात् प्रभृतिनि गणे अस्ति तत् शब्दाः कृ धातोः योगे विभाषा इत्यनेन गतिसमासः सो विभाषा इत्यनेन रूप अन्यत् रूपम् अपि अस्ति इति विभाषा गतिसमासः गतिसंज्ञा भवति अनन्तरं कृ धातोः कृते समासं कृत्वा मिथ्याकृत्य कृतन्तपदेन कृ धातोः कृतन्तपदेन मिथ्याकृत्य इति समस्तपदं जायते गतिसमासः सः सत्यवचनं मिथ्याकृत्य सभायां विवादं कृतवान् अस्तु अग्रे पठामि भगिनी चिन्ता थाट् अथवा रिफ्लेक्षन् चिन्ता कृत्य having reflected or thought about कार्यस्य परिणामं चिन्ता कृत्य एव निर्णयः करणीयः सो परिणामं the magnitude of it कार्यस्य परिणामं चिन्ता कृत्य एव निर्णयः करणीयः अस्तु having thought about परिणामं कार्यस्य परिणामं चिन्ता कृत्य एव निर्णयः करणीयः चिन्ता इति शब्दः अपि साक्षात् प्रभृतिनिगणे अस्ति कृञ् धातोः कृते गतिसंज्ञां प्राप्त्वा गतिसमासः जायते गतिसंज्ञा प्राप्य चिन्ता गतिसंज्ञां प्राप्य चिन्ता कृत्य इति गतिसमासः जायते कृञ् धातोः कृतन्तपदेन चिन्ता कृत्य इति गतिसमासः जायते समीचीनम् अस्तु भगिनि धन्यवादः इदानीम् उमा भगिनी अग्रे भगिनी तत्र चिन्ता कृत्वा अपि भवति किल विभाषा इत्यनेन न भवति वा आमां भवति किल अवश्यं भवति अस्तु अत्र केवलं समासस्य प्रसङ्गे उदाहरणानि दत्तानि भगिनि व्यस्तप्रयोगः तु सर्वत्र भवति समीचीनम् अवगतं प्रश्नः एव अस्ति तावत् भद्रा वेल् auspiciously न श्रूयते भगिनि उच्चैः भद्रा वेल् auspiciously भद्रा कृत्य अपि श्रूयते वा हलो वदतु श्रूयते वा श्रूयते वदतु ओके भद्रा कृत्य
having done well, blessed. Gaja means Gaja. No, Raja. Yeah, Raja स्वकीय राज्यं भद्राकृत्य प्रजाभ्यः ओके थैंक यू प्रजाभ्यः समर्पितवान् राजा स्वकीयं राज्यं भद्राकृत्य दट् इस् मङ्गलमयं कृत्वा प्रजाभ्यः समर्पितवान् अत्र भद्राकृत्य भद्रा इति शब्दस्य प्रयोगम् अस्ति उदाहरणं राजा स्वकीयं राज्यं भद्राकृत्य मङ्गलमयं कृत्वा प्रजाभ्यः समर्पितवान् ओके अग्रिमम् ओके रोचना प्लेसेंटली ब्राइटली रोचना कृत्य having made bright appealing rochana having made bright and appealing कलाकारः चित्रं रोचना कृत्य सर्वेभ्यः प्रदर्शितवान् कलाकारः चित्रं रोचना making it interesting okay रोचना कृत्य making it interesting रोचना कृते सर्वेभ्यः प्रदर्शितवान् सम्यक् भगिनि धन्यवादः तर्हि इदानीम् अग्रे किम् अनिमा भगिनी स्वीकरोति वा आं भगिनि नमस्ते आस्था इत्युक्ते रिगार्ड् और् केर् और् एफर्ट् आस्था कृत्य हेविङ्ग् रिगार्डेड् और् टेकन् केर् सः पितुः आज्ञाम् आस्था कृत्य कार्यं सम्पादितवान् यथा रामः पितुः आज्ञाम् आस्था कृत्य वनं गतवान् इति तादृशं तत् सम्यक् सम्माननं दत्त्वा कार्यं कृतवान् इति अर्थः अमा इति टुगेदर् अतः वित् अमा कृत्य इत्युक्ते हेविङ्ग् ब्राट् टुगेदर् आचार्यः शिष्यान् अमा कृत्य उपदेशं ददाति तेषां सर्वेषां सम्मेलनं कृत्वा किमपि उक्तवान् सङ्गृह्य अतः शिष्यान् अमाकृत्य उपदेशं ददाति इति अर्थः अग्रे सम्यक् पुष्पा आमाम् किमस्ति पुष्पा भगिनी किं वक्तुमिच्छति भगिनी अत्र अस्मि इति वक्तुमिच्छति वा अनन्तरम् अग्रिमं वदतु वदतु adda truly manifestly is the meaning and adda kritya having established clearly saha swakiyam swakiyam correct is that correct swakiyam स्वकीयं तर्कं राजा स्वकीयम् अस्तु स्वकीयं तर्कम् आधाकृत्य सर्वान् बोधितवान् having established clearly सर्वान् बोधितवान् अस्तु प्रजार्या क्षम्यतां prajarya extreme decaying prajarya kritya having reached extreme decay wow kalah shariram prajarya kritya kshinam karoti astu bahut samyak avre no तावदेव भगिनि अनन्तरम् अन्य कोऽपि इदानीं समीचीनं क्षम्यताम् अद्दा इति तु अव्ययशब्दः अस्ति किल तर्हि वाक्येषु अपि अद्दा इति शब्दः प्रयोगं कर्तुं शक्नुमः वा
अद्दा इति शब्दः अव्ययम् अस्ति, वाक्येषु प्रयोगं कर्तुं शक्नुमः इति इत्युक्ते किम् अस्ति? अद्दा इत्युक्ते सर्टन्लि इति उक्तं, सर्टन्लि ट्रूलि इति उक्तं किल, अतः तत्र यदि केनापि कोऽपि प्रश्नः पृच्छति अवश्यं वदामि अद्दा वदामि इति वक्तुं शक्नुमः वा? वक्तुं शक्नुमः, अवश्यं शक्नुमः। अस्तु अस्तु अस्तु, तदेव अस्ति, नूतनशब्दः अस्ति कारणात्। समीचीनम्। अद्दा कृत्य वदामि इति वक्तुं शक्यते, अथवा अद्दा वदामि इत्यपि वक्तुं शक्यते। हा, तदेव अद्दा वदामि इति वक्तुं शक्नुमः वा इति प्रश्नः अस्ति। अवश्यं वक्तुं शक्यते। अस्तु, भवती अग्रिमद्वयं करोतु। ओ अस्तु, प्राचार्य इति अभवत् किल, तत् अभवत् किल, पुष्पा भगिनी? प्राचार्य न, प्राचर्य। क्षम्यतां, प्राचर्य इति अभवत् वा, नो चेत् वक्तव्यं वा? अभवत् अग्रिमम्। अस्तु, प्राजरूहा, प्राजरूहा स्प्रौटिङ्ग् फोर्त्। अस्तु, प्राजरूहा कृत्य, हेविङ्ग् स्प्रौटेड् फोर्त्, क्षम्यतां, वर्षाकाले भूमिः अङ्कुरान् प्राजरूहा कृत्य शोभते। अस्तु, प्राजरूहा इत्युक्ते तत्र किसलः आगच्छति, प्रायः अङ्कुरस्य किसलः इति वदामः न, तत्र वर्षाकाले भूमिः अङ्कुरान्, भूमिः इति भवति वा, भूमेः अङ्कुरान्, तत्र भूमिः एव भवति वा, भूमिः अङ्कुरान् शोभते, भूमौ इति न भवति वा भगिनी? तत्र भूमिः एव शोभते, भूमिः शोभते, अङ्कुरान् प्रजातु। अस्तु अस्तु, भूमिः अङ्कुरान्, अवगतम् अवगतम्, अस्तु समीचीनं। बीजार्या सीड्स् आफ् मी, बीजार्या कृत्य, नो चेत् बीजार्या कृत्वा इति भवति, हेविङ्ग् साफ्टेन्ड् द सीड्। कृषकः क्षेत्रे बीजं बीजार्य कृत्य वपति। अस्तु, बीजर्या, क्षम्यतां न जाने तत्र, बीजर्या प्राजरूपा। अस्तु, बीजर्या। अस्तु, कृषकः क्षेत्रे बीजं बीजर्या कृत्य वपति। अस्तु भगिनि, तृतीयमपि करोमि। इदानीम् अन्य कोऽपि अस्तु अस्तु भगिनि, सरला भगिनी करोतु अग्रिमम्। संसर्या creeping, wandering, संसर्या कृत्य having wandered, spread, वायु सुगन्धं संसर्या कृत्य सर्वत्र प्रसारयति। द्वितीयम् अर्थं स्पष्टमस्ति। अर्थे लवणं, salting, seasoning, लवणीकृत्य having seasoned with a salt, पाचक भोजनं लवणीकृत्य सिद्धं करोति। वयं सर्वे अर्थे भगिनि, कथम् अर्थे अस्ति? अर्थे इति तत्र न भवेत्, लवणं तावदेव। एक्चुलि तत्र साक्षात् प्रवृत्तिगणे इति अस्ति, साक्षात् प्रवृत्तिगणे, साक्षात् प्रवृत्तिगणे अर्थे लवणे इत्येव दत्तमस्ति। अर्थे लवणम्, अर्थे अत्र न उपयुक्तं, लवणमेव। इत्युक्ते लवणम् इति शब्दस्य के अर्थाः सन्ति? लवणं साल्टिङ्ग्, सीसनिङ्ग्, द्वे अपि न। लवणम् इत्युक्ते तत्र सामान्य अर्थः लवणम् इत्युक्ते बलून् प्लांट्, सिक् सी साल्ट्। बलून् प्लांट्, वाट् इस् बलून् प्लांट् इति तत्र एकं सस्यं। I have to look at it. Okay. धन्यवादः भगिनि, धन्यवादः। साक्षात् प्रवृत्तिनि च इत्यत्र नो एक्चुअली स्पीकिङ्ग्, क्षम्यतां, तत्र अर्थे इति भिन्नः शब्दः भवेत्। अर्थे इति भिन्नः शब्दः, लवणम् इति भिन्नः शब्दः। तत्र अतिकृत्य इति अपि एकं स्थापनीयम्। अत्र किं जातम् इति चेत् तत्र कामा न जाता,
अर्थे कमा लवणम् इति भवेत् अर्थे तर्हि अर्थे इत्यस्य किञ्चित् समस्तपदं भवेत् अर्थीकृत्य इति तथा किमपि भवेत् तत्र अर्थे लवणम् इति भिन्नशब्दौ स्तः अर्थये इति वदनेन मीनिङ्ग् है न अहं स्थापयामि अग्रिमसप्ताहे स्थापयामि अग्रिमे अस्तु लवणीकृत्य च्वी प्रत्यय इति तस्य उपयोगः आं भगिनि च्वी प्रत्यय इति भाति न तदेव अग्रे उच्यते भगिनि च्व्यर्थः इति वाच्यम् इति वार्तिकमस्ति तत् पठामः इदानीम् उदाहरणं पश्यामि उष्णम् इति उष्णं न उष्णं कृतवती न इदानीम् अन्य भवती उदाहरणद्वयं कृतवती वा भगिनि ओके ओके तर्हि सर्वैः कृतम् इति भाति अनन्तकृष्णमहोदय कर्तुमिच्छति वा शीतम् उष्णं कृत्वा इत्यस्य उष्णीकृत्य सा उष्णीकृत्य चायपानं पिबति इति तत्र सा पातुं जलम् उष्णीकृत्य आनयति इति अस्ति शीतं कृत्वा शीतीकृत्य ग्रीष्मकाले वयं जलं शीतीकृत्य पिबामः इति अस्ति समीचीनम् अस्तु महोदय धन्यवादः विजयलक्ष्मी भगिनी उदाहरणद्वयं स्वीकरोतु आं भगिनि उदकम् उदकीकृत्य liquefying having turned into water उष्णता हिमम् उदकीकृत्य नदीषु प्रवहति आर्द्रम् moistening wetting आर्द्रीकृत्य having made wet moist सा वस्त्रम् आर्द्रीकृत्य काष्ठं स्वच्छं करोति अग्रे अपि पठामि वा भगिनि सम्यक् उदाहरणद्वयं कृतवती खलु इदानीम् अग्रिम उदाहरणद्वयम् अरुणा भगिनी करोतु आं भगिनि किम् आर्द्रं भगिनि आर्द्रं जातम् अग्रे अग्नौ अग्नौ अतः committing to fire agnau krutya having put into the fire saha asuddhani patrani agnau krutya nashtavan tadeva vashe subjugating controlling vashīkrutya having brought under control yogi manaha vashīkrutya samadhim gacchati वयम् ओके समीचीनं तर्हि अग्रे किम् उषा भगिनी करोति वा अस्ति वा भगिनी ओके उषा भगिनी अस्ति तर्हि वंशी भगिनी करोतु आं भगिनि कुत्र स्मः तत्र आर्द्रम् अग्नौ इति जातं किल तत्र अधुना अरुणा भगिनी किं पठितवती क्षम्यतां वशे जातं किल विकसने ब्लूमिङ्ग् ओपनिङ्ग् विकसने कृत्य हेविङ्ग् कास् टु ब्लूम् वसन्तः उपवनं विकसने कृत्य वसन्तः उपवनं विकसने कृत्य शोभयति अस्तु वसन्तः ओके विकसने तत्र निपातनं जातं किल भगिनि सप्तमी भक्तौ अस्ति इति कारणात् तत्र विकसने अस्तु विकसने इति अत्र विभक्तिः अपि कः तत्र टक् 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 करोति अत्र कस्यचित् मम मौस् अस्ति क्षम्यतां विहसने स्मैलिङ्ग् लाफिङ्ग् विहसने कृत्य सः बालकान् विहसने कृत्य वार्तां कथयति अस्तु विहसने हसने विहसने भेदः अस्ति वा भगिनि विशिष्टेन हसनं वा तत्र विहसने
विशिष्टप्रकारेण विशिष्टप्रकारे अतः तत्र सः बालकान् विहसने कृत्वा तदपि तत् यदि व्यस्तप्रयोगः भवति तर्हि विहसने कृत्वा अपि भवति वा भगिनि तत्र इति तथैव भवेत् विहसने कृत्वा ओ एवं वा अस्तु अव्ययशब्दः अस्ति अस्तु अग्रे पठामि वा अन्य कोऽपि पठन्ति अस्तु धन्यवादः भगिनी संशयः अस्ति तत्र उदकम् इत्यत्र उष्णता हिमम् उदकीकृत्य नदीषु प्रवहति इति समीचीनं वा किं कः अर्थः वाक्यस्य हीट् उष्णता इति अव्ययम् अस्ति खलु हिमम् अत्र उष्णता इति कर्ता कः इति प्रश्नः कर्ता नास्ति तत्र अतः कर्मणि प्रयोगे भवति इति भाति खलु न हिमम् उदकीकृत्य उष्णता हिमम् उदकीकृत्य नदीषु प्रवहति इति वाक्यं सम्यक् नास्ति समीकरोतु प्रवहति इत्यस्य कर्मणि प्रयोगः कथं भवति उह्यति इति वा उह्यति प्रोह्यति वा प्रोह्यति प्रौह्यति वा प्रौह्यति तत्र उष्णेन इति वक्तुं शक्यते खलु उष्णेन हिमम् उदकीकृत्य नदीषु नदीषु तत्रापि न न एकक्षणं भगिनि महोदय क्रियापदं किं प्रवहति इति कर्ता कः कर्ता हिमम् एव कर्ता हिमं नास्ति वा उदकीकृत्य इत्यस्य हिमम् उदकीकृत्य जलरूपेण नदीषु प्रवहति इति तत्र जलम् इति अद्य उष्णता हिमम् उदकीकृत्य जलं नदीषु प्रवहति इति भवितुमर्हति खलु अत्र उष्णता इत्यस्य अव्ययम् इति वा अव्ययम् तल् प्रत्ययः एवं भवितुमर्हति खलु उदकीकृत्य उदकमेव स्वीकरोतु उदकम् उष्णता हिमम् उदकीकृत्य उदकं नदीषु प्रवहति उष्णता हिमम् उदकीकृत्य उदकं नदीषु प्रवहति इति वक्तुमिच्छति वा ओके सम्यक् कृतवती धन्यवादः सम्यक् हिमम् एव उदकं भवति न कथम् उदकं वक्तव्यं पुनः न कर्ता कः इति प्रश्नः अत्र हिमम् एव भवति न हिमम् इति लिङ्गं किम् हिमं कर्मपदम् इति शब्दः अस्ति खलु हिमः अथवा हिमं वा हिमम् इति एव हिमम् इति वा दृष्ट्वा वदामि इत्युक्ते हिमम् इति अपि अस्ति हिमः इति अपि अस्ति द्वयमपि अस्ति तर्हि हिममेव नदीषु प्रवहति अतः हिमम् उदकीकृत्य इत्युक्ते यत् जलं नास्ति जलम् अभवत् जलीकृत्य नदीषु प्रवहति अतः पुनः जलम् इति वक्तव्यम् इति नास्ति इति भाति वाक्यं सम्यक् एव अस्ति खलु भगिनि हिमम् इति शब्दः अत्र कर्ता हिमः इति अपि भवितुमर्हति हिमम् इति अपि भवितुमर्हति किम् आम् हिमं प्रवहति हिमं कथं प्रवहति उदकीकृत्य प्रवहति नदीषु प्रवहति इति सम्यक् अस्ति वाक्यं भगिनी औषधम् अपि वक्तुं शक्नुमः वा न
किम् औष्ण्यम् इति औष्ण्यम् इति अपि वक्तुं शक्यते क्षै प्रत्ययान्तशब्दः औष्ण्यम् उष्णता अथवा उष्णत्वं यत्किमपि वदतु क्लेशः नास्ति ओके इतोपि तत्र उमा भगिनी भगिनी मूलप्रश्नः अस्ति उष्णीकृत्य अत्र अभूततद्भावे तेन सूत्रेण अपि सिद्ध्यति किल अनेन सूत्रेण कर्तुम् आवश्यकं वा तत्र किमस्ति उष्णीकृत्य इति वा उष्णं यत् जलम् उष्णं नास्ति उष्णीकृत्य पिबामि इति वक्तुं शक्नुमः किल अभूततद्भावे उष्णीकृत्य तत्र वदति वा उष्णम् इति शब्दः शीतम् इति शब्दः शीतीकृत्य च्वीप्रत्ययान्तशब्दः यतोहि तत्र अन्येषु पश्यतु विकसने कृत्य इत्यस्मिन् तु न भवति यतोहि तत्र विकसनं पूर्वम् अस्ति नास्ति इति न भासते परन्तु जलं शीतमस्ति उष्णीकृत्य पिबामि इति वक्तुं शक्नुमः किल नास्ति वा उष्णीकृत्य इति सत्यं तत्रापि भवितुम् अर्हति अत्र किमर्थं स्थापितम् इति तदेव तत्र तेन सूत्रेण यदि सिद्ध्यति तर्हि इदानीम् एतावता भगिनी एतावता सम्पूर्णतया न पठितम् अग्रे पठामः तदनन्तरम् अस्ति चेत् पृच्छामः इदानीं तत्र किमर्थम् इति न पठितं एतावता तदेकवारं पठामः तदनन्तरं प्रश्नाः सन्ति चेत् पृच्छामः ओके सम्पूर्णतया एकवारं पठामः तदनन्तरम् अस्तु इतोपि उदाहरणत्रयम् उमा भगिनी प्रतपने रेडियेटि हीटिङ्ग् प्रतपने कृत्य having made to glow heat okay so pratapane krutya it is meaning is radiating or heating so pratapane krutya okay pratapane krutya what sentence I can give you pratapane krutya or another column is there pratapane krutya कर्मकारः लोहं पृथक् कृत्य आकारं ददाति ओके कर्मकारः लोहं दट् इस् मेटल् पृथक् कृत्य आकारं ददाति ओके so second next one pradus okay manifestly visible pradurбhuya having appeared manifested one more column pradurбhuya one more column okay meghan drishtva suryah pradurбhuya prakashate okay manifested okay meghan pradurбhuya prakashate it shines sun is shining okay then namas saluting bowing namaskritya having offered salutations saluting namaskritya having offered salutations छात्रः गुरुं नमस्कृत्य पाठं पठति छात्रः गुरुं नमस्कृत्य पाठं पठति हियर् नमस्कृत्य एकः संशयः भगिनी नमस् और प्रागु सकारः अन्तिमे अस्ति सकारः विसर्गं भवति
कुत्र भगिनि? नार्मलि तु अत्र सकारः तिष्ठति कुत्र कस्मिन् उदाहरणे? लास्ट् टु नमः नमस्कृत्य इत्यत्र विशेषप्रयोगः भगिनि, अत्र सूत्रमस्ति. बिकास् नार्मलि सकारः अस्ति चेत् सफलजुसोरुः सूत्रस्य इट् बिकम्स् विसर्ग नो फैनलि. आमां नमस्कृत्य तत्र नमस्पुरस् गत्योः इति किमपि सूत्रमस्ति तत्र. नमस्पुरसोः गत्योः प्रतिसंज्ञकनमशब्दस्य पुरशब्दस्य च विसर्गस्य कवर्गे पवर्गे परे सकारादेशः भवति. ओके ओके. अपि च अत्र वंशी भगिनी भवती यत् पृच्छति समीचीनः प्रश्नः अस्ति, वस्तुतः उत्तमः प्रश्नः अस्ति. वस्तुतः अत्र मम दोषः अस्ति. अत्र वस्तुतः उष्णं कृत्य इति वक्तव्यमासीत्. तत्र च्वी प्रत्ययः नास्ति. च्वी प्रत्ययस्य अर्थे अस्ति परन्तु च्वी प्रत्ययः नास्ति. उदकं कृत्य च्वी प्रत्ययः तत्र इत्युक्ते अत्र आर्द्रं मया सर्वत्र तत्र च्वी प्रत्ययः न योजितः. केवलम् अत्र टङ्कनदोषः जातः. आर्द्रं कृत्य इति उदकं कृत्य इति अस्ति. च्वी प्रत्ययस्य अर्थः अस्ति परन्तु च्वी प्रत्ययः नास्ति. तत्र लवणीकृत्य अपि लवणं कृत्य एव भवति प्रायः न भवति. लवणं कृत्य इदानीं मया परिष्कृत्य इदानीम् एकनिमिषम् अहं स्क्रीन् रिफ्रेश् करोमि. पश्यतु. अत्र मया तत्र चतुर्षु उदाहरणेषु मया दोषः कृतः अस्ति. अतः तत्र च्वी प्रत्ययस्य अर्थः अस्ति परन्तु च्वी प्रत्ययः नास्ति. अस्तु समीचीनं. तर्हि तु समीचीनम्. अपि च उत्तङ्कदोषः एकः अपि अस्ति भगिनि. प्रादुर्भूय तत्र डबल् बकारः जातः. डबल् बकारः तत्र प्रादुर्भूय अनचि च भवति वा तत्र? अनचि च इति सूत्रं किं वदति? अचः परे हलः द्वे वा स्तः इति भवति इति. अतः परः यरः द्वे स्तः तस्य अनन्तरम् अच्वर्णः न भवेत्. अचोरहाभ्यां द्वे इति अपि अस्ति खलु. रेफात् अनन्तरं द्वित्वम्. अचः परस्य यः रेपहकारौ ताभ्यां परः यरः द्वे वा स्तः तद् अचोरहाभ्यां द्वे इत्यनेन. अस्तु अस्तु समीचीनं. समीचीनं. धन्यवादः. वशं कृत्य सर्वत्र वशीकृत्य इति न वशं कृत्य भवेत्. ओके. इदानीं मया समीकृतं. धन्यवादः. सम्यक् अस्ति. इदानीम् एकक्षणम् अहं स्क्रीन् रिफ्रेश् करोमि. सर्वत्र एवं भवेत्. पश्यन्तु. लवणं कृत्य, उष्णं कृत्य, शीतं कृत्य, उदकं कृत्य, आर्द्रं कृत्य इति एवं रीत्या भवेत्. तत्र च्वी प्रत्ययस्य श्रवणं न भवेत्. ओके. इदानीम् अग्रे अत्र वाक्यमस्ति तत् पठामः. तर्हि अनिमा भगिनी पठतु. आं भगिनि. श्वेतः इति वाच्यम् इति वार्तिकं. वार्तिकार्थः प्रकृतसूत्रेण या गतिसंज्ञा जायते स तु च्वी प्रत्ययार्थस्य विद्यमानतायां भवति. च्वी प्रत्ययः नास्ति चेदपि च्वी प्रत्ययार्थः विद्यमानः भवेत्. प्रकृतवार्तिकस्य सहकारेण प्रकृतसूत्रस्य अर्थः एवं भवति. च्वी प्रत्ययार्थेन युक्ताः साक्षात् इत्यादि शब्दानां कृ धातोः योगे विकल्पेन गतिसंज्ञा भवति.
एतेषां च्व्यर्थः अपि भवति इति ऐ मीन् अपि न च्व्यर्थः भवति इति वार्तिकं तत्र किं दत्तं प्रकृतसूत्रेण इत्युक्ते अस्माकं साक्षात् प्रबृद्धीनि च इति सूत्रेण गतिसंज्ञा जायते ते तत् च्वी प्रत्यार्थस्य विद्यमानतायां भवति अत्र अस्माकं सूत्रमस्ति साक्षात् प्रभृतीनि च इति सूत्रं तत्र तेषां सर्वेषां च्वी प्रत्यार्थः भवति इति तत्र च्वी प्रत्ययः साक्षात् नास्ति परन्तु तस्य अर्थः विद्यमानः अस्ति इति उक्तम् अतः विकल्पेन गतिसंज्ञा भवति इति आमाम् इत्युक्ते अत्र ये शब्दाः सन्ति समीचीनं विभाषा अस्ति इत्युक्ते अस्मिन् गणे ये शब्दाः सन्ति तेषाम् अत्र च्व्यर्थे एव प्रयोगः च्वी प्रत्ययः नास्ति तत्र वस्तुतः च्वी प्रत्ययः नास्ति परन्तु च्वी प्रत्ययस्य अर्थः अस्ति अत्र अतः सर्वत्र अत्र यानि उदाहरणानि सन्ति सर्वत्र च्वी प्रत्यार्थः अस्ति परन्तु च्वी प्रत्ययः न दृश्यते यथा अत्र साक्षात्कृत्य इत्यत्र अप्रत्यक्षं तत् प्रत्यक्षं कृत्वा इत्यस्मिन् अर्थे साक्षात्कृत्य परन्तु तत्र साक्षीकृत्य तादृशं किमपि नास्ति तत्र च्वी प्रत्ययः नास्ति अस्तु अतः च इति उक्तं वा भगिनी सूत्रे च्वी प्रत्ययः अस्ति इति च वा इत्युक्ते तत्र अभूत तद्भावे कृद्वस्ति योगे इति सूत्रं तु पञ्चमाध्याये अस्ति तस्मात् च्वी प्रत्ययार्थः अत्र कथम् आनेतुं शक्यते इदं साक्षात् प्रभृतीनि च इति सूत्रं तु प्रथमाध्याये अस्ति ऊर्यादि च्वी डाचस्य इत्यस्मात् आगतं भगिनि तदेव लिखितं न तत्र न च्वी इत्युक्ते उर्यादि च्वी डाचस्य इत्यस्मात् सूत्रात् च्वी प्रत्ययार्थः अत्र आगतः इति वा आम् आं तदेव लिखितं न ऊर्यादिवाचस्य इत्यत्र च्वी ग्रहणं इति इत्यतः च अर्थग्रहणम् इति मण्डूकप्लुति इति उक्तवती न तदेव अस्ति न तत्र अनन्तरं पश्यामि समीचीनं भवेत् भवती यद् वदति तत् समीचीनं स्यात् परन्तु अहम् एकवारं पश्यामि आम् आं पश्यतु भगिनी तर्हि च्वी प्रत्ययः इत्यस्य अर्थः अभूततद्भावस्य भावः भवति इति वा आं तावदेव अभूततद्भावः गृभस्य योगे सम्पद्य कर्तरि च्वी इत्यनेन यदा च्वी प्रत्ययः विधीयते तदानीं यः अर्थः इङ्गितः सः एव अर्थः अत्रापि इङ्गितः परन्तु च्वी प्रत्ययः नास्ति तर्हि अत्र नमस्कृत्य इत्यस्य किं वक्तव्यम् नमस्कृत्य इति वा इति अस्ति पूर्वं नमस्कारः इति तादृशं नासीत् इदानीम् आगतम् इदानीं नमस्कारः करोति किम् अस्तु इदानीम् अत्र उदाहरणद्वयं महोदय भवान् एव पठतु अनन्तकृष्ण महोदय पठामि भगिनि साक्षात्कृत्य साक्षात् कृत्वा यद् अप्रत्यक्षं तत् प्रत्यक्षं कृत्वा गच्छति इत्यर्थः अत्र तावदेव यत् प्रत्यक्षं न आसीत् तस्य प्रत्यक्षं कृतम् इति अप्रत्यक्षं प्रत्यक्षं कृतम् इति प्रत्यक्षं कृत्वा इति साक्षात्कृत्य लवणाङ्कृत्य इति अस्ति लवणं क्षम्यतां लवणङ्कृत्य इति अथवा लवणम् अनुस्वारसहित लवणं कृत्वा यद् अलवणं तत् लवणं कृत्वा इत्यर्थः मान्तत्वं निपातनात् इति अस्ति यः लवणयुक्तः नास्ति सः लवणयुक्तः भवति अलवणं लवणं कृत्वा इति लौकिकविग्रहवाक्यं लवणं कृत्वा इति अलौकिकविग्रहे साक्षात् प्रभृतीनि च इत्यनेन सूत्रेण लवणशब्दस्य कृ धातोः योगे गतिसंज्ञा जायते तादृशस्य गतिसंज्ञकस्य त्वा इति
कृदन्तेन सह गतिसमासः कुगतिप्रादेयः इत्यनेन सूत्रेण समासे अनैं पूर्वे त्वो ल्यप् इति सूत्रेण त्वा इत्यस्य स्थाने लबादेशः भवति लवणं कृ ल्यप् ह्रस्वस्य पीति कृति तुक् इत्यनेन ह्रस्ववर्णस्य तुगागमः भवति कृत् संज्ञके पित् प्रत्यये परे अत्र लवणं कृत्य मोनुस्वारः इत्यनेन लवणम् इत्यस्य मकारस्य स्थाने अनुस्वारः भवति अनुस्वारस्य स्थाने विकल्पेन परसवर्णादेशः भवति वा पदान्तस्य इत्यनेन सूत्रेण लवणं कृत्य इति लवणं कृत्य इति प्रातिपदिकं लभते त्वान्तं कृदन्तं त्वातोस्तु खसूनः इत्यनेन सूत्रेण अव्ययसंज्ञं भवति अतः तस्मात् त्वान्तात् सुबुत्पत्तिः यदा जायते तदा अव्ययात् आप्सुपः इत्यनेन सुप्रत्ययस्य लुक् भवति तर्हि लवणं कृत्य इति रूपे लभ्यते इति अस्ति बहु किमपि अस्ति एकैकस्य वदामि वा किञ्चित् विवरणम् अवश्यम् आमां करोतु अत्र शब्दः अस्ति लवणं कृत्य इति अथवा लवण अनुनासिकसहितलवणं लवणं कृत्य इत्यपि भवति अत्र लवणं कृत्वा इत्यस्य प्रथमं तु लवणम् इति शब्दः मान्तत्वम् अस्ति इत्यस्मात् कारणात् तस्य पदस्य मान्तत्वं निपातनात् इति इत्यनेन अत्र किमस्ति यः लवणयुक्तः नास्ति सः लवणयुक्तः भवति इति अस्ति अलवणं लवणं कृत्वा इति लौकिकविग्रहवाक्यं तत् पूर्वम् अस्माभिः दृष्टम् अत्र अलौकिकविग्रहवाक्यं भवति लवण अम् कृ त्वा इति यथा अलौकिकविग्रहवाक्ये तत्र साक्षात् प्रवृत्तीनि च इति सूत्रमस्ति तेन सूत्रेण तत्र लवणशब्दः साक्षात् इति गणे उक्तम् इत्यस्मात् कारणात् तस्य शब्दस्य कृ धातोः योगे गतिसंज्ञा जायते तर्हि गतिसंज्ञा प्राप्ता इदानीं यदा गतिसंज्ञा प्राप्ता तदानीं गतिसंज्ञकस्य त्वा इति कृदन्तेन सह समासः तत्र गतिसमासः भवति कुगतिप्रादेयः इत्यनेन सूत्रेण इदानीं समासः प्राप्तः इदानीं समासे अनैं पूर्वे त्वो लप् इदानीं लप् इत्यस्य आनेन त्वा इत्यस्य स्थाने समासे अनैं पूर्वे त्वा ल्यप् इत्यनेन सूत्रेण अत्र त्वा इत्यस्य स्थाने लब् आदेशः भवति तर्हि लवणं अनन्तरं कृ ल्यप् इति भवति इदानीं ह्रस्वस्य पीति कृति तुक् इत्युक्ते तत्र ल्यप् इति पित् कित् किमर्थं चेत् तत्र त्वा इत्यस्य स्थाने लप् भवति इत्यस्मात् कारणात् तस्य प्रत्ययः कित् अपि भवति पित् अपि भवति इति तस्य तुकागमः भवति तर्हि तत्र लवणं कृ इत्यस्य तत्र आगमः कृत्य इति रूपं भवति लवणं कृत्य इति इदानीं लवणं कृत्य मकारः तत्र सन्धिः मोनुस्वारः इत्यनेन तत्र लवणम् इति पदान्ते अस्ति इत्यस्मात् कारणात् अनुस्वारः भवति मकारस्य स्थाने स्वरः भवति अनन्तरम् अनुस्वारस्य स्थाने तत्र वा पदान्तस्य इत्यनेन सूत्रेण तत्र अनुस्वारस्य यै परसवर्णः इति भवति सामान्यतया अत्र पदान्ते अपि अस्ति इत्यस्मात् कारणात् विकल्पेन भवति इति तत्र अनुस्वारस्य स्थाने नकारादेशः लवणं कृत्य इति अस्ति तर्हि रूपद्वयं लवणं कृत्य इति प्रातिपदिकं प्राप्तम् इदानीं तत्र सुप्राप्तिः कथम् इति त्वान्तं कृदन्तम् इत्यस्मात् कारणात् त्वातो सुन् खसुनः इत्यनेन सूत्रेण अव्ययसंख्या विधीयते अतः तस्मात् शब्दात् सुबुत्पत्तिः यदा जायते तदा अव्ययात् आप्सुपः इत्यनेन सूत्रेण सुप् प्रत्ययस्य लुक् भवति तर्हि रूपम् एवमेव तिष्ठति लवणं कृत्य इति रूपद्वयम् समीचीनं सम्यक्
समीचीनं महोदय। अत्र वंशी भगिनी पश्यतु, ऊर्यादि च्वी दाचश्च इत्यत्र च्वीग्रहणम् इत्यतः च्वीग्रहणम्, ओके। अच्छगत्यर्थवदेषु इत्यतः च अर्थग्रहणं। च्व्यर्थः अस्मिन् सूत्रे च्व्यर्थः इति कथम् आगतम् इति चेत्, च्व्यर्थः इति कथम् आगतः इति चेत्, ऊर्यादि च्वी दाचश्च इत्यस्मात् च्वीग्रहणम्, अच्छगत्यर्थवदेषु इत्यतः च अर्थग्रहणं। तर्हि च्व्यर्थः इति अर्थः। तत्र चकारस्य विषये नास्ति, चकारः विषये नास्ति। अस्तु अस्तु। अस्मिन् सूत्रे च्व्यर्थः किमर्थम् इति चेत्, कथं च्व्यर्थः आगतः इति चेत्, ऊर्यादि च्वी दाचश्च इत्यत्र च्वीग्रहणम् अच्छगत्यर्थवदेषु इत्यतः च अर्थग्रहणम् इति कृत्वा, मण्डुकप्लुत्या इति कृत्वा अस्मिन् सूत्रे च्व्यर्थः इति, च्व्यर्थे एव एतेषां शब्दानां प्रयोगः इति अर्थः आयाति। तर्हि इदानीम् अत्र प्रश्नः, च इति शब्दः किमर्थम् अस्मिन् सूत्रे प्रयुक्तः इति चेत्, विभाषा इति, एकं तु विभाषा इति पूर्वस्मात् सूत्रात् विभाषा इति अनुवृत्तिः, अन्यत् तु क्रिया इति पदस्य अनुवृत्तिः, अन्यत् अपि वयं वक्तुं शक्नुमः। अत्र यथा भवती वदति, ऊर्यादि च्वी दाचश्च इत्यस्मात् च्वी इति अर्थः, च्व्यर्थः इति अत्र आगच्छतु इति कृत्वा चकारग्रहणम् इति अपि वक्तुं शक्यते, परन्तु अस्मिन् वाक्ये न्यासे तथा न दत्तम्। अस्तु अस्तु। अस्मिन् वाक्ये तु चकारस्य विषये नोक्तमेव, अत्र तु च्व्यर्थः इति कथम् आगतम् इति वदति। अस्तु अस्तु भगिनी, सम्यक् भगिनी। एकः उट्टङ्कदोषः अस्ति तत्र, अधुना समीकृतवती न, तत्र वशीकृत्य इत्यस्य वशङ्कृत्य इति लिखितवती, वशीकृत्य इति भवति प्रायः, पश्यतु कृपया। वशीकृत्य, समीचीनं। तत् समासअभावे खलु, किं वशीकृत्य, वशे कृत्वा इति समासअभावे भवति खलु। वशे कृत्य इति समासः, वशे कृत्वा इति समासाभावे। ओ, वशे इति अपि भवति वा? वशं न, वशे इति एव। अत्र साक्षात् प्रभृतिगणे वशे इति अस्ति, न तु वशे, वशम्। अपि च भगिनी, लवणं कृत्य इत्यत्र समासः अभवत्, तर्हि अनुस्वारः कथं भवितुम् अर्हति? तत्र पदमध्ये अस्ति लवणं कृत्य इति रूपद्वयं कथं? तत्र किं दत्तमस्ति? वापदान्ते, वापदान्तस्य इत्यनेन रूपद्वयं। परन्तु अत्र तु पदान्तः नास्ति खलु। पूर्वपदस्य पदान्तत्वम् अस्ति एव। एवं वा? समासे तु सुप्रत्ययस्य लोपानन्तरमपि प्रत्ययलोपे प्रत्ययलक्षणम् इत्यनेन पदत्वं वर्तते एव। अस्तु अस्तु। अतः लवणं कृत्वा, लवणं कृत्य इति साधु सामान्य। आमामाम्, ओके, समीचीनम्। ओके, अस्मिन् सूत्रे तत्र दोषाः सन्ति चेत् अहं परिष्करोमि, अनन्तरं सूचयन्तु, ईमेल् द्वारा सूचयन्तु, पश्यामि। अत्र एकम् उदाहरणमपि योजनीयम्, अर्थे इति शब्दे उदाहरणं योजनीयम्, अर्थे कृत्य इति उदाहरणम् अनन्तरं योजयिष्यामि। अर्थीकृत्य न, अर्थीकृत्य, किम् अर्थे अस्ति, अर्थीकृत्य न, श्री नास्ति तत्र, अर्थे कृत्य एव। अस्तु, इदानीम् अग्रिमपरिच्छेदं वयं पश्यामः। तत्र किम्, अस्तु, पुष्पभगिनी पठितुमिच्छति वा? यस्मिन् पक्षे गतिसंज्ञा न जायते। आम् आम् आम्, किं पठामि? यस्मिन् पक्षे गतिसंज्ञा न जायते, यस्मिन् पक्षे गतिसंज्ञा न जायते तस्मिन् पक्षे समासः न भवति।
किन्तु निपातसंज्ञा तु जायते एव निपातसंज्ञा अस्ति इति कृत्वा अव्ययसंज्ञा अपि जायते स्वरादिनिपातम् अव्ययम् इत्यनेन स्वरादिनिपातम् अव्ययम् इत्यनेन अव्ययसंज्ञा भवति न इत्यनेन सूत्रेण एतद् निपातसंज्ञा अव्ययसंज्ञा भवति इति कारणेन विभक्तेः लुक् भवति लवणं कृत्वा विभक्तेः लुक् भवति किं लवणसंज्ञा अव्ययसंज्ञा अस्तु लवणम् अव्यय नास्ति अव्यय अस्ति वा न सुबन्तम् इति रूपं लभ्यते लवणं कृत्य इति अव्ययम् अस्ति लवणम् एव अव्ययः लवणं कृत्य इति अव्ययम् ओ सर्वे आहत्य रूपत्रयं लवणं कृत्य लवणं कृत्वा अस्तु एतत्तु आहत्य सम्यक् भगिनी आहत्य इति अस्ति अत्र एतत्तु गतिसंज्ञा किं गतिसंज्ञा न भवति तत्र समासः न भवति परन्तु निपातसंज्ञा आगच्छति निपातसंज्ञा अस्ति इति कृत्वा अव्ययसंज्ञा अपि स्वरादिनिपातम् अव्ययम् एतत् सूत्रेण अव्ययसंज्ञा भवति सम्यक् वा इति कारणेन विभक्तेः लुक् भवति विभक्ति इति लवणं कृत्वा तद् विभक्ति नास्ति कृत्वा तद् अव्ययः तु कृत्वा इति वदनेन स्त्रीलिङ्ग आगच्छति वा न भगिनी कृत्वा इति शब्दः त्वाप्रत्ययान्तशब्दः अव्ययमस्ति खलु स्त्रीलिङ्गे कथम् आयाति तत्तु अव्ययं कृत्वा इति शब्दः अव्ययं विभक्ति अस्ति न कोऽपि इति रूपः एतत् लभ्यते प्रातिपदिकं नास्ति तत् प्रातिपदिकं नास्ति आहत्य रूपत्रयं लवणं कृत्वा ते सर्वे अव्ययेव लवणं कृत्य इति अव्ययं लवणं कृत्य इति अव्ययं लवणं कृत्वा इत्यत्र कृत्वा इति अव्ययं कृत्वा अव्ययं लवणं सुबन्तम् अस्तु समीचीनम् अस्तु भगिनि धन्यवादः इदानीम् अग्रे किं सरला भगिनी अग्रे पठति वा प्रातिपदिकं न लभ्यते किं प्रातिपदिकं न लभ्यते प्रातिपदिकमेव लवणम् इति इत्यत्र प्रातिपदिकं लवण इति प्रातिपदिकं लवणं कृत्य तद् अव्ययः न आमां तत्तु प्रातिपदिकं किम् लवणं कृत्य इत्येव प्रातिपदिकं सुप्रत्ययस्य लोपः अकार ओके कृत्य अस्तु अस्तु तर्हि मान्तत्वं निपातनात् सूत्रमस्ति साक्षात् प्रभृतिगणे लवणम् इति मकारान्तपाठस्य निपातनं कृतम् अतः लवणम् इति तिष्ठति मकारः विभक्ति इति मत्वा तस्य लुक् न करणीयं वयं प्रक्रियायां दृष्टवन्तः लवणम् इत्यस्य मान्तत्वं निपातनात् इति साक्षात् लवणं मकारयुक्त अनुस्वरयुक्त अपि मकारयुक्त इति तस्य प्रयोगः अस्ति तत् मकार यत् अस्ति इति विभक्ति मत्वा इत्यस्य प्रयोगः भवति तस्य लुक् न भवति साक्षात् निपातनम् अस्ति म अन्त यस्य इति मान्त भवति तो लवणम् इति मकार इत्यस्य अन्ते अस्ति प्रति मान्त अस्ति अन्य मिथ्या कृत्वा इति वयं दृष्टवन्तः विभाषाक्रियनेन यत् अनुवृत्तिः अस्ति
अस्मिन् सूत्रे यत् साक्षात् प्रभृतिनी च तत्र एकपक्षे ल्यबन्त इति दृष्ट्वा तत्र कृत्य इति मिथ्याकृत्य इति समासः भवति कुगति प्राद्य इति सूत्रेण मिथ्या कृत्वा इति व्यस्तप्रयोगः भवति तथैव चिन्ता कृत्वा भद्रा कृत्वा इति अस्ति समीचीनं भगिनी मान्तत्वं निपातनात् स्थूलाक्षरे अस्ति तत् एवमेव वा सूत्रं नास्ति खलु सूत्रं नास्ति तत्र सिद्धान्तकौमुद्यां वाक्यमस्ति इति कृत्वा मया एवं स्थापितं सिद्धान्तकौमुद्याम् अथवा काष्टिकायां कुत्र आसीत् अस्तु भगिनि अस्तु अस्तु अत्र स्थगनं कुर्मः वा भगिनी अत्र मिथ्याकृत्या इति आगच्छति मुद्रणदोष समीकरोमि भगिनि यदा टैपिङ्ग् करोमि तदानीं दोषाः तु भवन्ति एव किमपि न कर्तुं शक्नोमि दोषाः भवन्ति एव अत्र वर्गे पुनः पुनः दोषः अस्ति वदन्ति न कोऽपि लाभः समुच्चयं कृत्वा मह्यं प्रेषयन्ति चेत् लाभाय भवति नो चेत् अहं वर्गे सन्देशं प्रेषयन्ति यतोहि वर्गे एव पुनः पुनः दोषः अस्ति चेत् अहं जानामि दोषाः बहवः स्युः इति अहं जानामि अतः कृपया प्रेषयन्तु तदानीम् अहम् एकवारमेव समीकरिष्यामि to your phone number would be better email okay धन्यवाद भगिनी धन्यवादः नमस्कारः धन्यवादः नमो नमः धन्यवादः we were talking I think last week I don't remember एकक्षणं रेकार्डिङ्ग् स्थगनं करोमि